हिमांशु पुमान् इत्याभाति चराचरात्मक इदं यस्यैव मूर्त्यष्टक। कालिदासः तनुशब्देन प्रकृतिं वर्णितवान्। आचार्य शंकराः मूर्तिशब्देन प्रकृतिं सर्वां सूचितवान्। अतः प्रकृतिः सर्वदापि स्त्री एव भवति। माता स्त्री स्त्री इत्युक्तवती। स्त्री इत्युक्ते केवलं स्त्री इति शब्दमात्रं शृणुमः तर्हि कापि बलहीना इव अशक्ता इव भाति, किन्तु न, सर्वाः शक्तयः तत्रैव सन्ति इति माता उक्तवती एव। सत्त्वशक्तिः एका, तमश्शक्तिः एका, रजश्शक्तिः अपि एका। एकवारं माता महिलानां समावेशं कल्पितवती। तत्र समावेशे अहम् एकं गीतं तदानीं रचितवान्। वयं भारतवीरनार्यः इति एकं गीतं रचितवान् आसम्। तत्र सर्वविध, इदानीं तत् गीतं मनसि नास्ति, किन्तु वयं सर्वकार्याणि कर्तुं शक्नुमः। सत्त्वगुणः अस्ति, सत्त्वगुणेन पालनशक्तिरस्ति इत्यर्थः। तकारः तमोगुणं सूचयति। तमोगुणेन वयं अज्ञानक्रियाः सर्वाः अपि कर्तुं शक्नुमः। एवं रजोगुणेन सर्वमपि उत्पादयितुमपि शक्नुमः। अतः सृष्टिस्थितिलयकारिण्यः काः इत्युक्ते मातरः एव। अत एव वेदमनुज्य आचार्यः अन्तेवासिनमनुषा अस्ति। तत्र बहूनि उपदेशवाक्यानि उक्त्वा प्रथमं वदति मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव इति एवं क्रमः। मातृदेवो भव इत्युक्ते माता प्रथमगुरुरित्यर्थः। बालकस्य शरीरे उदरे स्थितस्य बालकस्य चतुर्थे एव मासे श्रवणेन्द्रियस्य उत्पत्तिर्भवति। श्रवणेन्द्रियं यदा सः कार्ये प्रवर्तयति तदानीं माता यत् श्रावयति तत् शृणोति। किमर्थं माता बहिरागमनानन्तरम् अक्षराणि बोधयति, पाठं बोधयति इति न, गर्भे पुत्रं वा शिशुं वा स्थापयित्वा यदा माता यत् करोति, यत् चिन्तयति, यद् आलोचयति तत्सर्वं शिशुः गृह्णाति। अत एव माता प्रथमगुरुर्भवति। मातृदेवो भव किमर्थं वक्तव्यं वेदमन्त्रेणापि इत्युक्ते प्रथमगुरुर्मातैव, अन्या भवितुं नार्हति। यतः सा धारयति, व्यवहारमपि शिक्षयति, यद्यद् वदति तत्सर्वं सम्यक् शृणोति। अतः गर्भे एव संस्कारं प्रथमं प्राप्नोति शिशुः। अतः शिशूनां बोधने मातुः प्रथमदक्षता भवेत्। पुत्रस्य उत्पत्त्यनन्तरं किञ्चित् कालं मातामह्याः समीपे स्थापयामि, किञ्चित् कालम् अन्येषां सकाशे स्थापयामि इति माता न चिन्तयेत्। माता सर्वदापि अहं मम पुत्रस्य उत्पत्तेः पूर्वमेव शिक्षयामि। मम पुत्रस्य उत्पत्त्यनन्तरं किं शिक्षयामि? उत्पत्त्यनन्तरम् अधिकं शिक्षितुं न शक्नोमि। उत्पत्तेः पूर्वमेव मम गर्भे एव शिशोः संस्कारः भवेत् इति मातरः तथा वर्धयन्ते स्म। किन्तु आधुनिककाले मातरः मातृत्वं न वर्धयन्ति। मातरः अपि स्वपुत्रीणामपि मातृत्ववर्धनार्थं प्रयत्नं न कुर्वन्ति। यथा इदानीं माता उक्तवती, एका योगिनी
शाटिकां धृत्वा योगं कर्तुं न शक्नोमि इति चिन्तयति, तदर्थं पाश्चात्यवेषं धृत्वैव अहं योगविद्यायां नैपुण्यं प्राप्नोमि इति एका माता चिन्तयति चेत्, माता उक्तवती शाटिकां धृत्वा भारतीयवेषमपि धृत्वा अहं शिक्षयामि इति सा योगमपि सा शाटिकां धृत्वा एव योगं कृतवती इति उक्तवती माता। अतः अस्माकं भावनाः इदानीं पाश्चात्यभावनाः जाताः। मातॄणां सर्वासामपि पाश्चात्यभावनाः जाताः इत्युक्ते भवत्यः न कोपं कुर्वन्ति, यतः वयं सर्वेपि तथा बहिः चिन्तयामः। वयं कार्यकर्त्र्यः तु तत् न चिन्तयामः, किन्तु इतर मातृः वयं पश्यामः चेत् यः कृषिं न करोति स एव मम पतिर्भवेत्, यः श्रमं करोति सः मम पतिर्न भवेत्, एवं मम पुत्र्याः अपि पतिर्न भवेत्। श्रमं नेच्छन्ति, एवं स्वतन्त्रकल्पनामपि नेच्छन्ति मातरः। विशेषेण पुरुषाः कदाचित् इच्छन्ति चेदपि एवं न, एतदेव भवतु इति आग्रहमपि कुर्वन्ति। एतत् सर्वं पाश्चात्यव्यामोहेन जातम् इति वयम् अङ्गीकुर्मः। किमर्थम् अस्माकं बालकेन्द्रकार्यक्रमाः इत्युक्ते केवलं प्रप्रथमं मातृत्ववर्धनार्थमेव बालकेन्द्रक्रियाः। यदि वयम् उत्तममातरः भवामः तर्हि भारतदेशस्य गुरुत्वम् उत्तममातृत्व स्थापनद्वारा एव भवति। कुटुम्बं कथं भवति अथवा ग्रामजीवनं कथं भवति, वृत्तयः कथं भवन्ति, सर्वाः वृत्तयः, सर्वजीवनविधानानि, सर्वव्यवहाराः स्त्री अधीनाः एव। केवलं पुरुषाः चेत् गृहमेव नास्ति। गृहिणी गृहमुच्यते इति वयं वदामः। गृहिणी गृहमुच्यते इत्युक्ते कुटुम्बस्य चिन्तनं कुर्यात्, एवं गृहस्य चिन्तनमपि कुर्यात्। इदानीं गृहस्य चिन्तनं कर्तुमेव वयं न इच्छामः। अस्माकं बालकानपि एकवारम् उपविश्य विवाहानन्तरम् एवं स्थातव्यं वत्से, विवाहानन्तरम् एवं कर्तव्यं वत्स इति मातरः काः अपि न बोधयन्ति। अत एव बालकेन्द्रशिक्षिकाः इदानीं सर्वमातॄणां दायित्वं स्वीकृत्य इतरमातरः यानि कार्याणि न कुर्वन्ति तानि सर्वाणि कार्याणि स्वयं मातृवत् कृत्वा प्रथमं मातृत्वं स्वीकृत्य केवलं शिशूनामेव बोधिकाः न भवन्ति, शिशूनां मातापितॄणामपि बोधिकाः भवन्ति बालकेन्द्रशिक्षिकाः। अतः इदानीं वयं संस्कृतभारत्यामपि बहु कार्याणि कृतवन्तः, प्रयत्नं कृतवन्तः। विद्यार्थिनाम् अपि शिक्षणानि कुर्मः, संस्कृतज्ञाः आगच्छन्तु इति वयं प्रयत्नं कुर्मः। किन्तु इदानीं सर्वत्र बालकेन्द्रशिक्षिकाणां द्वारा एव संस्कृतभारत्याः क्रियाः, कलापाः, विविधकार्याणि बहूनि भवन्ति। कार्यकर्तृषु अपि चैतन्यं मातरः एव कुर्वन्ति। कार्यकर्तॄणामपि मूलं कार्यकर्त्र्यः एव भवन्ति। गृहस्थव्रतजीविनः ये अस्माकं रमणमूर्तिसदृशाः इदानीं प्रायशः रात्रौ दिवा सर्वम् एतदेव चिन्तनं कृत्वा कर्तुं शक्नुवन्ति। अनारोग्यं प्राप्तमपि पृष्ठतः कृत्वा कार्यं कुर्वन्ति इत्युक्ते पृष्ठतः विद्यमाना शक्तिः एव कारणम्। अतः तादृशशक्तिं स्वीकृत्य इदानीमपि अत्र पुरुषकार्यकर्तारः कार्यं कर्तुं प्रभवन्ति चेत् मातॄणां वा पत्नीनां वा पुत्रीणां वा बलेन, यदि न कुर्वन्ति चेत् मातॄणां पुत्रीणां पत्नीनां तथा प्रेरकत्वं नास्ति इति वक्तव्यम्। अतः इदानीम् अस्माकं बालकेन्द्रकार्यकर्तॄणां सर्वासामपि एकं कर्तव्यं वर्तते, भारतीयमातृस्थापनं। भारतीयमातृत्वं यदि वयं स्थापयामः
तदा अस्माकं कार्यं किमपि न भवति। तावत्पर्यन्तम् अस्माकं निरन्तरम् एतत् भारतीयमातृत्वम् इदानीं भ्रष्टं वर्तते। तादृश भारतीयमातृत्ववर्धनार्थं वयं सर्वेपि वीरनार्यः भवामः। अत्र वयम् उपासनं कुर्मः, अनुग्रहं प्राप्नुमः, विजयमपि प्राप्नुमः। अचिरादेव अस्माकं संकल्पेन पुनः हिन्दूनां हिन्दुत्वं भवेत्, भारतीयानां भारतीयत्वं भवेत्, एवं जगतः विश्वगुरुत्वं भवेत्। गुरुर्ब्रह्मा इत्युक्ते माता एव ब्रह्म, गुरुर्विष्णुः इत्युक्ते माता एव विष्णुः, गुरुर्देवो महेश्वरः इत्युक्ते माता एव। तन्मातॄणां माता बालकेन्द्र शिक्षिका।